रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षकम् भक्तानां भयङ्कर्ता त्राता भव भवार्णवात्। नमो नमः प्रियाः श्रोत्रे वृन्दाः, अहं ऋचा झा कार्यक्रमस्य उद्घोषिका स्वागतं करोमि भवतां सर्वेषां संस्कृत साप्ताहिकी इत्येतस्मिन् कार्यक्रमे। अयि श्रोतारः, यथा भगवान् गणेशः सर्वेषां कार्याणां निर्विघ्नसमाप्त्यर्थं सर्वदा स्मर्यते तथैव आगच्छन्तु कार्यक्रमस्य निर्विघ्नतायै शृण्मः सुमधुरं सुभाषितम्, यच्च प्रस्तौति मम सहयोगिनी निधि झा। शक्यो वारयितुं जलेन हुतभुक् छत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समदौ दण्डेन गोगर्धभौ व्याधिर्भेषजसङ्ग्रहैश्च विविधैर्मन्त्रप्रयोगैर्विषम् सर्वस्यौषधमस्ति शास्त्रविहितम् मूर्खस्य नास्त्यौषधम्। अर्थात अग्नि जल से शांत होती है, सूर्य की धूप छाते से, मतवाला हाथी को तीक्ष्ण अंकुश से वश में किया जा सकता है, बैल और गधे को दंडे से सही रास्ता दिखाया जा सकता है, बीमारी का निदान औषधियों से और विष का उपशमन अनेक मंत्रों के प्रयोगों से शांत किया जा सकता है। अर्थात शास्त्रों में सब प्रकार की औषधि है, परंतु मूर्ख मनुष्य के लिए कोई औषधि नहीं है। अहो सत्यम्। प्रिय मित्राणि, साम्प्रतम् अग्रे सरामः प्रसंग प्रभागं प्रति, यत्र अद्य भगवतः गणेशस्य भावपूर्णं स्तवनं विदधाति मम सहयोगी गणेश हेगडे। अथ संकष्टनाशन गणेश स्तोत्रम् प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपतिस्तोत्रम् षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिम् च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। हरिः ओम्। अति सुन्दरम्। प्रिय बान्धवाः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विक वृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय
उपस्थितास्ति मुदिता वेतालः। प्रधानमन्त्री नरेन्द्र मोदी शुक्रवासरे परीक्षा पे चर्चा इत्येतस्मिन् कार्यक्रमे छात्रैः, शिक्षकैः, अभिभावकैः च समं संवादं कृतवान्। अथ परीक्षायां सफलतायै विद्यार्थिभ्यः शुभकामनाः प्रदत्तवान्। सर्वोच्च न्यायालयेन एकस्मिन् महत्वपूर्णे निर्णये पश्चिम बंगाल प्रशासनं निर्दिष्टं यत् तत् कर्मचारिभ्यः अवशिष्टं प्रतिशतं 25% महार्घताव्ययं प्रदद्यात्। प्रियाः श्रोतृवृन्दाः, साप्ताहिकी वार्ताभिः जागतिकघटनाविषयं ज्ञात्वा पुनः उपस्थिताहं ज्ञानविज्ञान प्रभागान्तर्गतम् एकं साक्षात्कारमादाय। मम सहयोगिना सुरेशचन्द्र शर्मणा सह संवादाय उपस्थितोऽस्ति श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य साहित्य विभागस्य सहायकाचार्यः डॉक्टर सौरभ दुबे वर्यः। रत्नाकर धौत पदां हिमालय किरीटिनीं ब्रह्मराजर्षि रत्नाढ्यां वन्दे भारतमातरं वन्दे संस्कृतमातरम्। प्रियाः श्रोतारः, सम्प्रति वेला समागता विद्वद्भूषितालङ्कारयुतवर्याणां साक्षात्कारस्य। अद्य साक्षात्कार ज्ञान विज्ञान प्रभागे एतस्मिन् अंके स्कन्दगुप्तं लक्षणावाद विमर्श इत्यादीनां काव्य नाटक विधानां रचनाकारः नैकोपाधि सम्मानभूषितः संस्कृत विद्वांसः डॉक्टर सौरभ दुबे वर्याः समुपस्थिताः सन्ति। सम्प्रति महोदयः श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये साहित्य विभागे सहायकाचार्य पदरूपेण भूषितः। महोदयस्य अत्र मंगलवचांसि स्वागतं व्याहरामि। आकाशवाणी पक्षतः अहं सुरेश चंद शर्मा। धन्यवादाः। भवतां रोचकान् मनोहरान् सर्वेषां पक्षतः कृतान् प्रश्नान् आदृत्य धन्यवादान् व्याहरामः। यद् भवद्भिः अत्र अस्मादृशेभ्यः एतादृशं संस्कृत आलापं कर्तुम् अवसरः कल्पितः। धन्यवादाः संस्कृत रसिकानां, संस्कृत श्रोतॄणां भवतां सर्वेषामपि। पुनरपि संस्कृतं भवन्तः पठन्तु, संस्कृतम् अभ्यस्यन्तु, संस्कृतं गायन्तु। धन्यवादः। मान्य महोदये, संवादक्रमे प्रथमे श्रोतारः ज्ञातुमुत्सुकाः संस्कृत भाषायाः प्राचीनत्व विषये। एतत् प्राचीनत्वं किमर्थं, तत्र किं प्रमाणं, कृपया ज्ञापयन्तु। भवतः प्रश्नः अत्यन्तं समीचीनः अस्ति। यत् संस्कृतभाषामादाय सनातनधर्मावलम्बिनः वदन्ति यत् इयं भाषा अत्यन्तं प्राचीना अस्ति, कर्मकाण्डस्य भाषा अस्ति, अस्माकं भाषा अस्ति इति। किमर्थम्? अस्य प्रश्नस्य उत्तरविषये वदामि। इयं संस्कृतभाषा देवभाषा, गीर्वाणभाषा, वेदोपनिषद ग्रन्थानां भाषा वर्तते। अस्यामेव भाषायां विश्वस्य सर्वप्राचीनं पुस्तकम् अनया एव भाषया प्राप्यते। विश्वस्य प्राचीनतमं पुस्तकमस्ति ऋग्वेदः। मानवसभ्यतार्थं यदा मानवानां सृष्टिः जातः तदा मानवसभ्यतार्थं मानवजीवनोपयोगिनः उपदेशाः अपि अनया भाषयैव दत्ताः। वेदोऽखिलो धर्ममूलम् इत्यादि वचनेन सर्वाभिः भाषाभिः तासां साहित्यं लिखितम् अस्ति। अस्या भाषायाः इदं वैशिष्ट्यमस्ति, न केवलं कर्मकाण्डम् अत्र लिखितम् अस्ति, न केवलं दर्शनम्, अपितु मानव जीवनस्य सर्वान् अपि पक्षान् आश्रित्य अनया भाषया उपदेशाः कृताः सन्ति। मानव जीवनस्य सर्वेपि पक्षाः, जीवन दर्शनस्य पक्षाः भवन्तु, आचार विचारस्य पक्षाः भवन्तु, धर्मशास्त्रस्य, स्मृतिशास्त्रस्य, मानव कर्तव्यस्य, वर्णाश्रम व्यवस्थायाः, ब्राह्मण क्षत्रिय वैश्य शूद्रादीनां कर्म विषये वा भवतु, अनया भाषयैव सर्वेपि विषयाः लिखिताः विवेचिताः च सन्ति। अतः अस्या भाषायाः प्राचीनत्वम् अस्ति। बहु सम्यक् महोदय। सम्प्रति प्रश्नः यत् केचन जनाः संस्कृतभाषायाः काठिन्यपक्षम् आलापयन्ति, अतः ज्ञातुमिच्छन्ति श्रोतारः यत् संस्कृतभाषायाः सरलीकरणाय के उपायाः। द्वितीयः प्रश्नः भवतां वर्तते, संस्कृतभाषायाः इतोपि सारल्यम् आनेतुम् अथवा संस्कृतभाषा इतोपि सरला भवतु तदर्थं के उपायाः? उत्तमः प्रश्नः अस्ति भवतां। पश्यन्तु, भाषायाः द्विविधः स्तरः भवति। एकः स्तरः भवति शास्त्रीयस्तरः, साहित्यस्तरः, अपरः स्तरः भवति
लौकिकस्तरः व्यावहारिकस्तरः। यया भाषया साहित्यं लेखनीयं भवति, यया भाषया जीवन सम्बन्धित घटनाः भाषोपभाषा माध्यमेन लेखनीया भवन्ति, भाषया सूत्रीकर्तव्याः भवन्ति, तदर्थं काचित् भाषा अपेक्षते। किन्तु वाग्व्यवहारस्य, जीवन सञ्चारस्य, लोकयात्रा निर्वाहकस्य विशेषस्य अपि भाषा भवति। सा भाषा भवति लौकिकी भाषा, व्यावहारिकी भाषा। साहित्ये रचनासु वा भाषा कठिना भवितुम् अर्हति, किन्तु व्यावहारिक स्तरे भाषा सरला भवतु। तदर्थम उपायाः सन्ति। प्रसिद्धानां पदानामेव अतिशयेन प्रयोगः कर्तव्यः। क्लिष्टानां शब्दानां नितान्तं यथा संभवं वा त्यागः कर्तव्यः। सरला कठिनं प्रति इति नियमेन आदौ सरलाः ये धातवः सन्ति, सरलाः शब्दाः सन्ति, पर्याय शब्दाः ये सन्ति, पर्याय शब्देषु अपि, पर्यायकोशे अपि ये प्रसिद्धाः सन्ति तेषां व्यवहारः कर्तव्यः। द्विवचनस्य प्रयोगः नितान्तं न करणीयः, एकवचनस्य बहुवचनस्य वा। एवमेव संस्कृते प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः भवति। तत्र प्रथमपुरुषस्य, उत्तमपुरुषस्य च वाग्व्यवहारः भवतु। एवमेव विभज्य भक्तिप्रयोगः कर्तव्यः। यथा कारकसन्दर्भे वयं वदामः तदा वयं साक्षात् कृते, पठनाय, अर्थम् इत्यादि शब्दानाम् अन्ते प्रयोगः कर्तव्यः। यथा गृहं गन्तुम् इच्छति, गन्तुं भवति, गमितुं भवति, लेखितुं भवति इति वयं न जानीमः, तर्हि इति गृहगमनार्थं, भोजनार्थं, लेखनार्थम्। एवमेव यथा वधू शब्दस्य चतुर्थी विभक्ते एकवचने रूपं किमस्ति वयं न जानीमः, तर्हि वधू कृते एवं भूतः प्रयोगः कर्तव्यः। एवं च सरल भाषायाः सरलीकरणाय कथाग्रन्थाः ये सन्ति, पंचतंत्र ग्रन्थाः ये सन्ति, तत्र प्रयुक्ताः शब्दाः, तत्र लिखिताः शब्दाः, तत्र प्रासंगिकाः शब्दाः एव अस्माभिः असकृत् प्रयोक्तव्याः। तेन भाषा इतोपि मुखे, इतोपि व्यवहारे, इतोपि जीवन व्यवहारे च आगमिष्यति। अहो सम्यक्तया ख्यापितं भवद्भिः मान्य महोदय। संस्कृत भाषा तु बहुविध गुण समृद्धा। परमपि ज्ञातुमिच्छामः यत् संस्कृत भाषायाः कैः गुणैः आकृष्य संस्कृत पठनाय प्रेरणा मिलते। अन्य भाषया अनूदितं साहित्यमपि अस्ति, तत् साहित्यस्य अध्ययनेनैव अस्माकं विकासः सम्भवति। तर्हि संस्कृत लिखित साहित्यस्य अध्ययनाय का आवश्यकता इति भवतां उत्तममस्ति। पश्यन्तु, संस्कृतम् एतदर्थं पठनीयम्, आचार संशुद्ध्यर्थं संस्कृतं पठ, नैतिक शिक्षार्थं संस्कृतं पठ, जीवन विमलीकरणार्थं, जीवन संशुद्ध्यर्थं संस्कृतं पठ, अस्मत् संस्कृति, अस्मत् पूर्वज गौरवं स्मर्तुं संस्कृतं पठ, संस्कृते निहितं ज्ञानं सर्वत्र प्रकाशयितुं संस्कृतं पठ। ध्यायन्तु, अस्माकं संस्कृत भाषा न केवलं भाषा मात्रम्, अपितु अस्माकं संस्कृत भाषा, अस्माकं भारतदेशः आचार प्रधान देशः। अनयैव भाषया विवेकानन्दः, रामकृष्णः, मण्डनमिश्रादयः, अनेके दार्शनिकाः अनया भाषया लिखितं साहित्यं जीवने अवतार्य मोक्षपदवीं प्राप्तवन्तः। देशे च क्रान्तिकारी परिवर्तनं च आनीतवन्तः। अयं भाषा न केवलं प्रचार मात्राय, अपितु आचारात् प्रचारं प्रापयति। इयं भाषा, अस्माकं भाषा आदौ आचारमूला भाषा। अस्माकं भाषा वदति यद् अस्माकं निहितः संस्कारः अस्ति, अस्माकं निहितं ज्ञानम् अस्ति, तद् ज्ञानं ग्रन्थगतं, पत्रगतं, हृद्गतं मा भवतु, अपितु जीवने अवतीर्णं भवतु, जीवनं परिमार्जितं भवतु, जीवनं संशुद्धं भवतु, जीवनं परिनिष्ठितं भवतु, जीवने आचरितं ज्ञानं दृष्ट्वा अन्येपि तथाविधम् आचरणं कर्तुं शक्नुवन्ति। तादृशी भाषा गीतायामपि उच्यते, यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। लोकस्य अनुवर्तनं कदा भवति? यथा ते ज्येष्ठाः यादृशम् आचरणं कुर्वन्ति, यथा आचरणं कुर्वन्ति तथा तेषां पृष्ठे लोकः अपि तादृशम् आचरणं करोति। अतः एतदर्थं संस्कृतम् अवश्यं पठनीयम्, अभ्यसनीयम्। संस्कृते निहितं सुभाषितगतं साहित्यं यदि जीवने एकैकमपि यदि वयम् अवधारयामः, आचरणे आनयामः,
तर्हि अस्माकं ताः शिक्षाः प्राप्य लोकः सर्वः अपि लोकः शिक्षितः भवति। मान्यवर्याः अत्रागत्य स्वीय आशीर्वचोभिः ज्ञानगङ्गाप्रवाहाय भवताम् एकवारं पुनः बहु धन्यवादाः, सादरं प्रणामाः, नमो नमः। महोदय, भवतामपि हार्दम् अभिनन्दनमस्ति। अयं कार्यक्रमः तावत् रुचिकरः, मनोहरः, सर्वेषां कुतूहलजनकः, स्फूर्तिकरश्च वर्तते। अत्र आगत्य अहमपि आनुकूल्यम् अनुभवामि। भवताम् अयं कार्यक्रमः संस्कृतविषयकः सर्वत्र प्रतिष्ठां प्राप्नोतु। संस्कृतविषये एतादृश उपक्रमस्य सञ्चालनाय भवन्तः सर्वेपि अभिनन्दनार्हाः सन्ति। पुनः धन्यवादाः, अभिनन्दनम्। अहो, रुचिकरा एषा चर्चा। अयि संस्कृतसेवारताः श्रोतारः, आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे, यत्र विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति मम सहयोगी पुनीत त्रिपाठी। संस्कृत भाषायाः प्रचाराय प्रसाराय च भारत प्रशासनस्य शिक्षा मन्त्रालयस्य अन्तर्गतं नवदिल्ल्याः भारतीय भाषा समितेः स्थापना कृता अस्ति। समितेः तत्त्वावधाने फरवरी मासस्य 6-7 दिनाङ्कयोः हरियाणा संस्कृत विद्यापीठे सरलीकृत मानक संस्कृत विषये कार्यशाला आयोजिता आसीत्। भारतीय विद्याभवनस्य विशेष शैक्षिक उपक्रमस्य भारतीय विद्याभवनस्य संस्थापक अध्यक्षस्य कुलपतेः च डॉक्टर के.एम. मुंशी वर्यस्य पुण्यतिथ्यावसरे वेदान्ते व्यावहारिक प्रयोगः इत्यस्मिन् विषये आभासीय व्याख्यानम् आयोजितम्। प्रियाः श्रोतारः, आयान्तु कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे, यत्र बालानां ज्ञानवर्धनाय साधना शर्मणा सह शृण्मः एकां कथाम्। बालाः, अद्य मम कथायाः शीर्षकः वर्तते परीक्षायां चर्चा। अर्जुन नाम्ना एकः छात्रः आसीत्। परीक्षा समीपे अस्ति इति दृष्ट्वा सः अत्यधिकं चिन्तितः जातः। सः निरन्तरं पठनम् आरब्धवान्। विश्रामः न, भोजनं न, क्रीडा न, समयस्य नियमः न। फलतः तस्य मनः अशान्तं, शरीरं च अस्वस्थं जातम्। एकदा अर्जुनः मात्रा पित्रा च सह विद्यालयम् आगच्छत्। तदा आचार्यः अवदत्, वत्स, परीक्षायाः सन्नद्धता भयस्य विषयः नास्ति। यदि प्रतिदिनं योजनाबद्धया रीत्या अभ्यासं करोषि तर्हि अध्ययनं भारं न भवति। अर्जुनः तदनुसारं नित्यम् अभ्यासम् अकरोत्। मनः शान्तं, पुनः आत्मविश्वासश्च जागृतः जातः, येन परीक्षा सम्यक् जाता। तर्हि बालाः, भवताम् अपि परीक्षा समीपस्था वर्तते। अलं चिन्तनेन भयं मा कुरु। अद्य प्रभृति एव प्रतिदिनं योजनाबद्धया रीत्या अध्ययनं कुरु। परीक्षायाः आगामिन्यः शुभकामनाः। अयि श्रोतृजनाः, बालवल्लरी प्रभागस्य अनन्तरम् अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतमिति, यत्र मम सहयोगिनी सुषमा कुमारी श्रावयति संस्कृत हिंदी उड़िया भाषासु कानिचन वाक्यानि। प्रथमं वाक्यमस्ति, महाशिवरात्रि एक पवित्र त्योहार है। संस्कृत भाषायां महाशिवरात्रि एकः पवित्र पर्व वर्तते। उड़िया भाषायां महाशिवरात्रि एक पवित्र पर्व अटे। द्वितीयं वाक्यमस्ति, इस दिन भगवान शिव शंकर की पूजा की जाती है। संस्कृत भाषायां अस्मिन् दिवसे भगवान शिव शंकरः पूज्यते। उड़िया भाषायां एहि दिने भगवान शिव शंकर पूजा करा जाए। तृतीयं वाक्यमस्ति, शिव भक्ति से मन को शांति मिलती है। संस्कृत भाषायां शिवः करुणा शक्तिः च प्रतीकः अस्ति। उड़िया भाषायां शिव भक्ति मने शांति और शक्ति प्रदान करे। धन्यवादः। निश्चितमेव ज्ञानवर्धकः स्यात् अयं संगमः। अयि श्रोतृवृन्दाः, अधुना तु कालः समायातः प्रस्थानवेलायाः। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवमेकम् अङ्कमादाय पुनः उपस्थास्यामहे। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टिप्रक्रियाम् अस्मभ्यं प्रेषयितुं शक्नुवन्ति। अस्माकम् ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। नमो नमः।